ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं गतपाठे यद्यत् पठितवन्तः तत् एकवारं स्मरामः। गतपाठे अस्माभिः जातिरप्राणिनाम् इति सूत्रे विशिष्टः विचारः विहितः। जातिरप्राणिनाम् इति कथयति प्राणिवर्जजातीनां जातिवाचिनां द्वन्द्वे एकवद् भवति इति। उदाहरणं तत्र धाना शष्कुली इति। ततः प्रत्युदाहरणं तत्र अस्माभिः विगतपाठे दृष्टमासीत्। द्रव्यजातीयानामेव इति तत्र अस्माभिः सिद्धान्तः पठितः। नैवयुक्तमन्यसदृशाधिकरणे तथा ह्यर्थगतिः इत्यादि न्यायद्वारा परिभाषाद्वारा अप्राणिनाम् इति निषेधेन तद्भिन्नानां तत्सदृशानां च द्रव्यवाचकानामेव ग्रहणं भवति, न तु रूपरस न तु गुणजातीयानां तत्र ग्रहणं भवति, न च क्रियाजातीयानां तत्र ग्रहणं भवति इति अस्माभिः विचारः कृतः। ततः जाति प्राधान्ये सत्येव च अयम् एकवद्भावः भवति, जाति अप्राधान्ये सति तु अयम् एकवद्भावः न भवति। तदर्थं तत्र उक्तं द्रव्यविशेषविवक्षायां तु बद्रामरकानि इति एव प्रयोगः भवति। जातेः प्राधान्यं तु बद्रामरकम् इति प्रयोगः भवति इति विस्तरेण अस्माभिः चर्चा कृता। ततः परं सूत्रम् आरब्धं। विशिष्टलिंगो नदीदेशो ग्रामाः, तस्य सूत्रार्थः दृष्टः। तत्र उदाहरणं दृष्टं। सूत्रस्य अर्थः कः नाम ग्रामवर्ज नदीदेशवाचिनां भिन्नलिंगानां समाहारे द्वन्द्वे एकवत् स्यात्। द्वन्द्वे एकवत् समासः, द्वन्द्वे विवक्षिते एकवद् भावः भवति इति। तत्र विशिष्टलिंगः इति शब्दस्य विशिष्टः अर्थः अस्माभिः दृष्टः। तन्नाम भिन्नलिंगः, लिंगाः सन्ति ये शब्दाः ते। अतः द्वन्द्वे एकवद्भावः भवति इत्युक्तम्। अतः तत्र उद्ध्यश्च इरावती च, उद्ध्येरावती, तत्र उद्ध्य इति शब्दः पुल्लिङ्गे भवति, नदवाचकः, नदीवाचकः इरावती इति स्त्रीलिङ्गे भवति। अतः उद्ध्येरावती इति प्रयोगः साध्यते। ततः परं गंगा च शोणश्च इति उदाहरणमपि साधितं। तत्रापि विशिष्टलिङ्गत्वं वर्तते, नाम भिन्नलिङ्गत्वं वर्तते। अतः गंगा तत्र स्त्रीलिङ्गे भवति, शोण इति तत्र पुल्लिङ्गे भवति। अतः एकवद्भावः भवति। एतावत् पर्यन्तम् अस्माभिः तत्र विचाराः कृताः। इदानीम् अग्रे अस्माभिः नदीवाचकानां विशिष्टलिङ्गानाम् एकवद्भावस्य उदाहरणं दृष्टं। परन्तु इदानीं देशवाचकानां भिन्नलिङ्गानाम् एकवद्भावस्य उदाहरणं द्रष्टव्यं वर्तते। तदर्थं मूले कथयति किं कुरवश्च कुरुक्षेत्रञ्च, कुरुक्षेत्रम् इति। प्रकृते कथम अलौकिक विग्रहः इति चेत् कुरु जस् इति, ततश्च कुरुक्षेत्र सु इति। कुरुजस् कुरुक्षेत्र सु इत्यवस्थायां तत्र चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। किमवशिष्यते? कुरुक्षेत्र इति अवशिष्यते। तत्र अल्पाच वर्तते कुरु, अतः तस्य पूर्वनिपातः भवति इति वयं जानीमः। अल्पाचतरम् इति सूत्रम् अस्माभिः पठितं वर्तते। ततः तत्र एकवद्भावः वक्तव्यः अस्ति। परन्तु ततः पूर्वं शब्दद्वयस्यापि विभिन्नलिङ्गत्वम् अस्ति वा इति द्रष्टव्यमस्ति। इति चेत् विभिन्नलिङ्गत्वम् अस्ति एव। कथम्?
कुरु शब्दः पुल्लिङ्गस्थः, कुरुक्षेत्र इति शब्दः नपुंसकलिङ्गस्थः। अतः विशिष्टलिङ्गत्वं मिथः अस्ति एव। विशिष्टलिङ्गत्वात् प्रकृते एकवद्भावः भवति। स च अयं च समाहारस्थः समाहारस्थ एव एकवद्भावः। अतः कुरुक्षेत्रम् इत्येव भवति। सु इति एकवचनस्थः एव प्रत्ययः आयाति। कुरुक्षेत्रम् इत्येव भवति। कुरुक्षेत्रे अथवा कुरुक्षेत्राणि इति तु न भवति, कुरुक्षेत्रम् इत्येव भवति। अतः देशवाचकौ एतौ शब्दौ द्वन्द्वे स्तः, तत्रापि भिन्न लिंगे स्तः अर्थात विशिष्ट लिंगे स्तः, अनयोः लिंगभेदः वर्तते। अतः कृत्वा अत्र एकवद्भावः भवति। समीचीनम्। इति देशवाचकानां शब्दानाम् उदाहरणं दत्तम्। वृत्तिकृता तु प्राचीन ग्रन्थे तु तत्र कुरुजाङ्गलम् इत्यपि एकम् उदाहरणं दत्तं वर्तते। कुरुदेशः तथा कुरुजाङ्गलदेशः। कुरुजाङ्गल इति शब्देनापि कश्चन देशः व्यवह्रियते। तत्रापि तद्वदेव कुरुशब्दः पुल्लिङ्गे, कुरुजाङ्गल इति शब्दः नपुंसकलिङ्गे। अतः विशिष्टलिङ्गत्वम् आयाति, ततः देशवाचकत्वमपि अस्य समासस्य वर्तते एव। अतः प्रकृते समाहारद्वन्द्वसमासः भवति, एकवद्भावश्च भवति। अतः कुरुजाङ्गलम् इत्यपि उदाहरणं दृश्यते प्राचीने ग्रन्थे। समीचीनम्। अस्य उदाहरणस्य तु नाम देशवाचकस्य उदाहरणस्य तु व्याख्यात्र विचारः न कृतः। अस्तु, व्याख्यात्र यस्य प्रत्युदाहरणस्य विचारः करिष्यते वयं तत् द्रक्ष्यामः। सद्यः प्रत्युदाहरणानि यानि आरब्धानि वर्तते मूले ग्रन्थकारेण, तानि अस्माभिः अवलोक्यन्ते। तत्र उच्यते भिन्नलिङ्गानां किम् इति। विशिष्टलिङ्गः इत्युक्तम्। तत्र नदीवाचकाः सन्ति ये शब्दाः ते, अपि च देशवाचकाः सन्ति ये शब्दाः ते। ते यदा विशिष्टलिङ्गत्वं नाम भिन्नलिङ्गत्वं यदा भजन्ते तदा एव तत्र एकवद्भावः भवति। यदि विशिष्टलिङ्गत्वं नास्ति, समानलिङ्गत्वमेव अस्ति, तर्हि तु तत्र एकवद्भावः न भवति। एवं खलु? समाहारोऽपि न भवति, इतरेतरयोगद्वन्द्वः भवति। समीचीनम्। तदर्थं तत्र वर्तते किं गंगा यमुने पृच्छति। आदौ प्रत्युदाहरणे तत्र पृच्छति भिन्नलिङ्गानां किं नाम सूत्रे विशिष्टलिङ्गः इति यदि नोच्येत तर्हि येषां शब्दानां नदीवाचकानां वा देशवाचकानां वा तत्र समानमेव लिङ्गं वर्तते, तत्रापि एकवद्भावः स्यात्, समाहारश्च स्यात्। यथा गंगा यमुने, गंगा च यमुना च गंगा यमुने इत्येव भवति। अत्र वयं पश्यामः गंगा इति शब्दः स्त्रीलिङ्गे वर्तते, यमुना इत्यपि शब्दः स्त्रीलिङ्गे एव वर्तते। अतः प्रकृते अविशिष्टलिङ्गत्वात् अथवा विशिष्टलिङ्गाभावात् एकवद्भावः अपि न भवति। अपि तु एकवद्भावः न भवति चेत् समाहारोऽपि न भवति, अपि तु तत्र इतरेतरयोगद्वन्द्वः अत्र भवति। अतः गंगा यमुने इति प्रयोगः उच्यते। वस्तुतः अयं समाहारे एकवद्भावः इति अस्ति सिद्धान्तः। समाहारे एव अयम् एकवद्भावः, इतरेतरद्वन्द्वे अयम् एकवद्भावः न भवति इति। तर्हि समाहारस्य अपि च एकवद्भावस्य अस्ति कश्चन मिथः सम्बन्धः। समीचीनम्। तं सम्बन्धं आदाय एव तत्र एकवद्भावः समाहारश्च प्रवर्तते। यत्र तु तदेव समानलिङ्गत्वमस्ति, तत्र प्रकृतसूत्रेण एकवद्भावः न क्रियते। तत्र तु इतरेतरयोगद्वारा
परपदस्य एव प्राधान्यं भवति। तत्र पर्वल्लिङ्गं द्वन्द्व तत्पुरुषयोः अथ गङ्गा यमुने इति प्रयोगः भवति इत्यर्थः। एवमेव अग्रे कथयति मद्रकेकयाः इति। मद्राश्च केकयाश्च देशविशेषाणां नाम वर्तते। मद्र इति शब्दः अपि देशवाचकः वर्तते, केकय इति शब्दः अपि देशवाचकः वर्तते। अतः ते च एतौ देशवाचकशब्दौ तत्र पुल्लिङ्गे व्यवह्रियेते। अतः उभयोः अपि समानलिङ्गत्वं वर्तते, विशिष्टलिङ्गत्वं नास्ति इति कृत्वा तत्र मद्रकेकयाः इत्येव उदाह्रियते। तत्र बहुवचने कुतः द्विवचने कुतः न इति चेत् मद्र शब्दवाच्याः बहवः देशाः भवितुम् अर्हन्ति, केकय शब्दवाच्याः अपि बहवः देशाः भवितुम् अर्हन्ति। अतः तत्र बहुत्वप्रयोगः कृतः वर्तते इति। तत्र विशालदेशः मद्रदेशः, सः मद्रदेशः अस्ति अस्य स्थानविशेषस्य, तत् स्थानविशेषः अपि मद्रदेशे अन्तर्भूतः स्थानविशेषः अपि मद्रशब्देन व्यवहर्तुं शक्यते। अतः प्रकृते बहुत्वेन किं ज्ञातव्यं नाम एते महादेशे अवान्तरदेशाः ये सन्ति तेऽपि अत्र तच्छब्देनैव व्यवह्रियमाणाः वर्तन्ते। यथा वदामः खलु वयम् अद्यत्वेपि, अहम् अद्यत्वे केरलेषु अस्मि। केरलेषु को अभिप्रायः नाम केरलदेशे केरलस्य अपि कस्यचित् एकः भागः सः अपि केरलशब्देनैव व्यवह्रियते, अपरः भागः सः अपि केरलशब्देनैव व्यवह्रियते। केरले विद्यमानाः सर्वेपि देशाः अर्थात् स्थानविशेषाः केरलशब्देन व्यवह्रियते। तदा तत्र बहुत्वविवक्षाम् आदाय वयम् एवं रीत्या देशनाम्नः बहुत्वं प्रयुञ्ज्महे। अतः प्रकृतेपि मद्रकेकयाः इति बहुवचनत्वेन तत्र प्रयोगः कृतः दृश्यते। समीचीनम्। एवञ्च अत्र समानलिङ्गत्वात् एकवद्भावः न भवति। यदि तु विशिष्टलिङ्गः इति पदं न स्यात् सूत्रे तर्हि अत्रापि एकवद्भावः स्यात्, मद्रकेकयम् इति अनिष्टः प्रयोगः स्यात्, सः मा भूत्। अतः तत्र सूत्रे विशिष्टलिङ्गः इत्युच्यते। एवं खलु। एतत् प्रत्युदाहरणद्वयं प्रदाय अग्रे प्रत्युदाहरणं प्रस्थास्यते। तत्र आदौ पृच्छति अग्रामाः किम्। निषेधः उक्तः खलु अग्रामाः इति, नाम एते नदीवाचकाः शब्दाः अथवा एते देशवाचकाः शब्दाः ग्रामवाचकाः शब्दाः न स्युः। एवं खलु। भिन्न विशिष्टलिङ्गास्तु स्युः, विशिष्टलिङ्गत्वं तु अपेक्षितमेव, परन्तु ग्रामवाचकाः न स्युः। कस्यचित् ग्रामस्य नाम तत्र न स्यात् येन काचित् नदी व्यवह्रियमाणा वर्तते अथवा कश्चन देशः व्यवह्रियमाणः वर्तते। अतः तादृशग्रामवाचकः शब्दः यदि अस्ति तर्हि तु तत्र एकवद्भावः न वक्तव्यः। अस्तु, तर्हि तादृशं स्थलं किम् इत्येतत् कथयति अग्रे। किम् अग्रामाः किम् जाम्बवं नगरम्। जाम्बवम् इति नगरं वर्तते, शालुकिनी ग्रामः इति। जाम्बवशालुकीन्यौ इति। जाम्बवं तु वर्तते नगरं, नगरवाचकत्वं भजते। तत्र परन्तु शालुकिनी इति यः शब्दः वर्तते सः शब्दः तत्र शालुकिनी यः शब्दः वर्तते सः शब्दः ग्रामवाचकः वर्तते। अत्र कथयति कः व्याख्याता पश्यन्तु। जाम्बवशालुकीन्यौ इति कथयति अग्रामाः इत्यनेन ग्रामावयवकद्वन्द्वपर्युदासः विवक्षितः इति। नाम तादृशः द्वन्द्वः यस्य द्वन्द्वस्य कश्चन अवयवः ग्रामवाचकः भवति। नाम किमपि एकं पदम् अथवा कश्चन शब्दः ग्रामवाचकः यदि भवति तर्हि तत्र एकवद्भावः न भवति इति। अग्रे कथयति अयं च द्वन्द्वः
नगरग्रामो भय अवयवकः अपि ग्रामावयवकः इति तस्य पर्युदासः इति भावः। समीचीनम्। तत्र जाम्बवं तु किञ्चन नगरं वर्तते, शालुकिनी कश्चन ग्रामः वर्तते, एवं खलु। अतः प्रकृते विशिष्टलिङ्गो नदीदेशो ग्रामाः इत्यनेन एकवद्भावः भवितुं नार्हति। कुतः? यतः शालुकिनी इति ग्रामवाचकः शब्दः वर्तते। अतः तत्र ग्रामवाचकत्वात् प्रकृते विशिष्टलिङ्गो नदीदेशो ग्रामः इत्यत्र विद्यमानेन अग्रामाः इति प्रयोगवशात् तत्र समासः न भवति इति उक्तं खलु। ग्रामवर्ज नदीदेशवाचिनां भिन्नलिङ्गानां, नाम ते नदी वाचकाः शब्दाः देशवाचकाः च शब्दाः ग्रामवाचकाः न स्युः इति। अतः तत्र प्रकृते कश्चन देशविशेषः अस्ति। कः? शालुकिनी इति देशविशेषः नाम स्थानविशेषः इत्यर्थः। परन्तु सः कश्चन ग्रामः वर्तते, प्रसिद्धः ग्रामः वर्तते। ग्रामनाम्नि सः शब्दः रूढः वर्तते। शालुकिनी कश्चन प्रसिद्धः ग्रामः वर्तते। एवमेव जाम्बवम् इति यद् वर्तते तत् किञ्चन नगरं वर्तते। अतः नगरवाचिनां तु तत्र भवितुमेव नार्हति, यतः नगरवाचकानां तु तत्र समावेशः एव नास्ति क्व सूत्रे। एवमेव यदि क्वचित् कश्चन तत्र ग्रामवाचकः शब्दः वर्तते तर्हि ग्रामवाचके शब्दे सति तत्र एकवद्भावः न भवति इत्यर्थः। एतौ उभौ अपि शब्दौ जाम्बव अपि च शालुकिनी इति उभौ अपि शब्दौ देशवाचिनौ अपि स्तः। परन्तु यत्र देशवाचिनौ स्तः तत्र एकः तत्र जाम्बवम् इति नगरवाचकमपि वर्तते, अपि च शालुकिन् इति ग्रामवाचकमपि वर्तते। अतः देशवाचिनौ इमौ स्तः, परन्तु क्वचित् ग्रामवाचिनौ अपि एतौ शब्दौ व्यवह्रियेते, ग्रामवाचिनौ अपि एतौ शब्दौ व्यवह्रियेते इति कृत्वा एव प्रकृते एकवद्भावः न भवति अग्रामाः इति प्रतिषेधवशात्। समीचीनम्। अतः प्रकृते इतरेतरयोगः एव भवति। जाम्बव शालुकिन्यौ इति। समीचीनम्। शालुकिनी तत्र स्त्रीलिङ्गे व्यवह्रियमाणं नाम वर्तते कस्यचित् ग्रामस्य। कस्यचित् ग्रामविशेषस्य, ग्रामशब्दः तु पुल्लिङ्गे, परन्तु तस्य ग्रामविशेषस्य या आख्या वर्तते, या संज्ञा वर्तते, सा संज्ञा पुल्लिङ्गे एव भवतु इति आवश्यकं नास्ति। बहूनां ग्रामाणाम् अद्यतनलोके अपि, अद्यतनव्यवहारे अपि स्त्रीलिङ्गे अपि नामानि श्रूयन्ते, नपुंसकलिङ्गे अपि श्रूयन्ते, पूर्वमपि स्त्रीलिङ्गे अपि नपुंसकलिङ्गे अथवा पुल्लिङ्गे अपि ग्रामाणां नामानि श्रूयन्ते स्म। अतः शालुकिनी इति स्त्रीलिङ्गे अस्ति इति कृत्वा जाम्बव शालुकिन्यौ। अत्रापि जाम्बव इति शब्दः यः वर्तते तस्य अल्पाच्तरत्वं वर्तते। अतः अल्पाच्तरत्वात् तस्य पूर्वनिपातः भवति। अतः जाम्बव शालुकिन्यौ इति प्रयोगः तत्र भवति। यदि तु ग्रामवाचकः शालुकिनी इति शब्दः न भवेत् तर्हि तु अत्र एकवद्भावः भवितुम् अर्हति स्म, परन्तु सः ग्रामवाचकः शब्दः वर्तते इति कृत्वा प्रकृते एकवद्भावः न भवति। इतः पूर्वम् अस्माभिः यानि उदाहरणानि दृष्टानि, नदीवाचकानि वा अथवा देशवाचकानि वा, तेषु यः कोऽपि शब्दः ग्रामवाचकः नास्ति। कुरुः यः कोऽपि ग्रामः नास्ति। कुरुक्षेत्रः ग्रामत्वेन न व्यवह्रियते। गङ्गा, शोण, उद्ध्य, इरावती एते सर्वे शब्दाः ग्रामत्वेन न व्यवह्रियन्ते। अतः एव तत्र समासः जातः। अतः एषा व्यवस्था
अस्माभिः अत्र एकवद्भावे कर्तव्ये अवश्यं बुद्धौ स्थापनीया भवति। समीचीनम् इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्यात्रा गतसूत्रे किमपि अन्यदपि उच्यते वा पश्यामः। अग्रामः इत्यनेन ग्रामावयवक द्वन्द्वपरिदासः विवक्षितः। अस्तु, अयञ्च द्वन्द्वः ग्रामनगर उभयावयवकः अपि ग्रामावयवकः इति तस्य परिदासः इति भावः स्पष्टीकृतः। सर्वोऽपि विषयः अस्माभिः स्पष्टीकृतः बहुधा। परिदासः नाम कश्चन निषेधविशेषः। प्रसज्य प्रतिषेधः परिदास प्रतिषेधः इति अस्माभिः पूर्वमपि असकृत् चर्चितः वर्तते गतेषु प्रकरणेषु भवतु नाम। अग्रे इदानीं सूत्रं पठामः। अग्रे सूत्रं भवति तावत् साक्षात् अग्रिममेव सूत्रं क्षुद्रजन्तवः इति। क्षुद्रजन्तवः इत्यत्र एकमेव पदं वर्तते। क्षुद्रजन्तु इत्यस्य शब्दस्य तत्र प्रथमा विभक्तेः बहुवचनं भवति क्षुद्रजन्तवः इति। पुल्लिङ्गे तत्रापि प्रथमा विभक्तेः बहुवचने। समीचीनम्। कथं तत्र विग्रहः अर्हति, कथं भवति? क्षुद्राश्च ते जन्तवश्च। क्षुद्रजन्तवः कर्मधारय समासः वर्तते। कर्मधारय तत्पुरुष समासः वर्तते। तत्र द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यस्मात् सूत्रात् द्वन्द्वः इत्यनुवर्तते। द्विगुरु एकवचनम् इत्यस्मात् एकवचनम् इति अनुवर्तते। अर्थः कथ्यते। तत्र अर्थकरणं कर्तव्यं। कथयति व्याख्याता कथयति येषां द्वन्द्वे एकवत् इत्यर्थः। मूले अपि सूत्रार्थः कृतः वर्तते। फलितमाह किम् येषां समाहारे एव द्वन्द्वः इति। पुनः स्मारयन् अस्ति, पश्यन्तु। येषां समाहारे एव द्वन्द्वः एकवत् स्यात्, नाम समाहारे एव द्वन्द्वे, द्वन्द्वः न क्षन्तव्यः, येषां समाहारे एव द्वन्द्वे, तत्र शाकल्यलोपः वर्तते। येषां समाहारे एव द्वन्द्वे एकवत् स्यात्। समाहारे एव द्वन्द्वे इति कुतः इति सिद्धान्तः अस्माभिः बहुवारं चर्चितः वर्तते। विशिष्टलिङ्गो नदीदेशो इत्यत्रापि चर्चितः। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इति सूत्रारम्भसमये अपि अयं सिद्धान्तः अस्माभिः चर्चितः आसीत्। भवतु। उदाहरणे प्रविशामः। यूकालिक्षम् इति। तत्र क्षुद्रजन्तवः के इत्यस्मिन् विषये अपि अग्रे चर्चा भविष्यति, वदिष्यति। मूले अपि वदिष्यति, अग्रे अपि अस्माभिः स्पष्टता करिष्यते, व्याख्याने अपि करिष्यते। सद्यः उदाहरणे ये जन्तवः परिगणिताः ते क्षुद्रजन्तवः सन्ति इत्येव बुद्धौ स्थापयन्तु भवन्तः। किमुक्तम्? यूकालिक्षम् इत्युक्तम्। कथं तस्य विग्रहः व्याख्यात्रा क्रियमाणः वर्तते। विग्रहः पश्यन्तु। यूकाश्च लिक्षाश्च इति विग्रहः। यूकजस् लिक्षजस् अनेकमन्यपदार्थे क्षन्तव्यः। चार्थे द्वन्द्वः इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक् यूकलिक्ष इति आयाति। यूकः नाम अर्थः वक्ष्यते, अग्रे वक्ष्यते। यूकः नाम कः, लिक्षः नाम च कः। सद्यः वयम् अत्र एकवद्भावं कुर्मः। यूकलिक्ष एकवद्भावे सति तत्र एकत्वं भवति। तत्र लिक्षा इति शब्दद्वयमपि इदम् आकारान्तत्वमेव भजते। एकवद्भावः भवति, समाहारः भवति, समाहारत्वेन एकवद्भावः भवति। समाहारः अस्ति इति कृत्वा सनपुंसकमित्यनेन नपुंसकलिङ्गत्वं भवति।
नपुंसकलिङ्गत्वेन ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन सूत्रेण अस्य प्रातिपदिकस्य ह्रस्वत्वविधानं भवति। अतः यूकालिक्षा इत्यत्र अन्ते यः आकारः वर्तते सः आकारः अरूपेण श्रूयते। अतः यूकालिक्ष इति लभ्यते। यूकालिक्ष इति अवस्थायां ततः सु तस्य स्थाने अम् यूकालिक्षम् इति प्रयोगः सिद्ध्यति। का नाम यूकाः का नाम च लिक्षा इति कथयति अग्रे। व्याख्यातारं पश्यन्तु। केशबहुले शिरः प्रदेशे स्वेदजाः जन्तुविशेषाः यूकाः लिक्षाश्च प्रसिद्धाः। एवं खलु। केशबहुले शिरः प्रदेशे नाम शिरः प्रदेशः तादृशः यत्र केशानां बाहुल्यं भवति, अधिकाः केशाः भवन्ति। वस्तुतः केशबाहुल्ये सत्येव यूकाः अथवा लिक्षाः भवन्ति इति नास्ति। प्रतिदिनं यदि स्वच्छताः क्रियन्ते तर्हि ताः केशाः अपि च लिक्षाः नापि भवन्ति। परन्तु ये जनाः येषां जनानां शिरस्सु अधिकाः केशाः भवन्ति ते नियमेन तत्र स्वच्छतां न पालयन्ति यदि, तर्हि तेषां शिरसि जायमानेन स्वेदेन एव ताः यूकाः अथवा ताः लिक्षाः उत्पद्यन्ते। एवं खलु। तत्र प्रान्तीयभाषासु अथवा हिन्द्यां जू इति कथयन्ति। कस्य कृते? यूका इत्यस्य कृते। लिक्षा अर्थात् लीख इत्यपि व्यवहारः वर्तते भाषान्तरे। प्रकृते तु अस्माभिः संस्कृतेन यदि अवगन्तव्यं तर्हि तस्य साक्षात् दर्शनं कर्तव्यम्, अथवा प्रकृते यथा कथयन् अस्ति केशबहुले नाम अधिकाः केशाः यदा शिरसि भवन्ति तदा शिरः प्रदेशे स्वेदजाः नाम स्वेदेन ये उत्पन्नाः भवन्ति जन्तुविशेषाः ते यूकाः अथवा लिक्षाः उच्यन्ते। तेषां समाहारः यूकालिक्षम् इति। अतः कञ्चन जनं तादृशम् अथवा काञ्चित् महिलां तादृशीं दृष्ट्वा अयं व्यवहारः भवितुम् अर्हति। भोः पश्य तव शिरसि तु यूकालिक्षम् एव वर्तते, अर्थात् यूकानां लिक्षाणां च समाहारः एव वर्तते इत्यर्थः, समूहः एव वर्तते इत्यर्थः। अग्रे कथयति एकत्वं नपुंसकह्रस्वत्वं च। अत्र एकत्वं भवति ततः नपुंसकह्रस्वत्वं च भवति इति। अतः यूकालिक्षम् इत्येव भवति। सा प्रक्रिया पूर्वम् उक्ता एव वर्तते। इदानीम् अग्रे कथयति क्षुद्रजन्तवः नाम के। तदर्थं मूले कथयति किम्? आनकुलात् क्षुद्रजन्तवः इति कथयति। नकुलपर्यन्ताः क्षुद्रजन्तवः इति भाष्यादिति भावः इति। नाम तत्र अण्वाकारादारभ्य नाम यावान् आकारः अणोः भवति ततः आरभ्य नकुलः यः भवति खलु जीवविशेषः, सर्पस्य शत्रुविशेषः, तावत्पर्यन्तं ये जीवाः वर्तन्ते ते सर्वेपि जीवाः क्षुद्रजीवाः भवन्ति, क्षुद्रजन्तवः भवन्ति इति। क्षुद्रशब्दस्य वस्तुतः अर्थः तुच्छः इति भवति। तुच्छत्वं भजन्ते नाम तुच्छजीवाः ते भवन्ति। क्षणिकं तेषां जन्म भवति, क्षणिकं च मरणं भवति। अतः केचन तु अधिककालं यावदपि जीवन्ति, सर्पादयः, नकुलादयः, काकादयः। परन्तु लघीयसः जीवादारभ्य यः दृग्गोचरोऽपि न भवति ततः आरभ्य नकुलपर्यन्ताः ये जीवाः ते क्षुद्रजन्तवः भवन्ति इति महाभाष्यग्रन्थे तथा उक्तं वर्तते। महाभाष्यग्रन्थे अपि कदाचित् स्मृत्यादिग्रन्थानाम् अभिप्रायम् उक्त्वा एव ऋषिणा महर्षिणा पतञ्जलिना उक्तं स्यात् इति तत्र गत्वा तस्य महाभाष्यस्य तत्र दर्शनं कर्तव्यं, पङ्क्तिः तत्र पठनीया। अपि च तत्र यदि कश्चन तत्र मार्गः लभ्यते तर्हि स्मृत्यादिग्रन्थेषु अपि अस्य विषयस्य अस्माभिः विमर्शः कर्तुं शक्यते। नाम क्षुद्रजन्तवः नाम के,
जन्तूनां का कोटिः क्षुद्रजन्तुषु अन्तर्भवति इति भवतु। तर्हि ये केऽपि अन्येऽपि ये क्षुद्रजन्तवः भवन्ति तेषां समाहारे विवक्षिते एकवद्भावः भवति। एवमेव अन्यदपि उदाहरणं तत्र वक्तुं शक्नुमः। दंशमशकम्, दंशाश्च मशकाश्च दंशमशकम्। दंशः अपि च मशकम् इति एतौ उभौ अपि क्षुद्रजन्तू भवतः इति कृत्वा एकवद्भावः भवति। एवमेव कीटपिपीलिकम्, कीटाः पिपीलिकाश्च अथवा कीटः पिपीलिकश्च, अनयोः तत्र समाहारद्वन्द्वे सति एकवद्भावे सति च कीटपिपीलिकम् इति अस्माभिः वक्तुं शक्यते। एवमेव काकबकम् अथवा बककाकम् इति किमपि तत्र समाहारत्वेन अस्माभिः व्यवहर्तुं शक्यते इति एतावान् विषयः क्षुद्रजन्तवः इति सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशन्तः स्मः। अग्रिमे सूत्रे तत्र अग्रिमं सूत्रम् एवं भवति, येषां च विरोधः शाश्वतिकः इति। तस्य सूत्रस्य पदच्छेदः द्रष्टव्यः आदौ। येषाम् इति षष्ठी विभक्तेः बहुवचने भवति। यद् इति दकारान्तस्य सर्वनाम शब्दस्य, च इति अव्ययं भवति, विरोधः इति प्रथमा विभक्तेः एकवचनं भवति, शाश्वतिकः इत्यपि प्रथमा विभक्तेः एकवचनं भवति। तदेव द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यतः द्वन्द्वः इत्यनुवर्तते। अपि च द्विगुरेकवचनम् इत्यतः एकवचनम् अनुवर्तते। यथा गतसूत्रेषु तद्वत् अत्रापि अग्रेपि सर्वत्र एकवद्भावप्रकरणे तयोः अनुवर्तनं भवत्येव। समीचीनम्। सूत्रस्य अर्थः द्रष्टव्यः, सरलः एव। तत्र शाश्वतिकः इत्यस्य शब्दस्य अर्थः स्पष्टीकर्तव्यः वर्तते। व्याख्यातारं पश्यन्तु। येषाञ्च कथयति, शेषपूर्णेन सूत्रं व्याचष्टे। नाम व्याख्यात्रा शेषपूर्णेन सूत्रं व्याख्याति। किम्? येषां प्रागवत्, नाम येषां विरोधः, परस्परं विरोधः, मिथः शाश्वतिकः विरोधः भवति। किञ्चित् कालाय अथवा एकनिमेषाय विरोधः, एकस्यै घण्टायै वा विरोधः, तथा न शाश्वतिकः प्रसिद्धः विरोधः। कदापि मैत्री न भवति, सर्वदा विरोधः एव येषु परस्परं भवति। एवं खलु? तेषां समाहारद्वन्द्वे तत्र एकवद्भावः भवति इति। समाहारद्वन्द्वे एकवदित्यर्थः इत्युक्त्वा अग्रे कथयति व्याख्याता, शश्वत् इति अव्ययं सदा इत्यर्थे वर्तते। शश्वत् इति किञ्चन अव्ययं वर्तते, तस्य अर्थः भवति सदा इति। ततः भवार्थे ठञ्, नाम शश्वद्भवः शाश्वतिकः, ठस्थाने इकादेशः आदिवृद्धिः, शाश्वत् इक मेलनेन शाश्वतिक, सुसस्य ऋत्वे विसर्गे शाश्वतिकः। अतः सर्वदा यद् भवति तत् शाश्वतिकं भवति इति तत्र, अथवा यः भवति सः शाश्वतिकः भवति। सः कः? विरोधः। स च सूत्रे उक्तः वर्तते। सिद्धिविषये कथयति किम्? शश्वत् ठक्, ठकः इकादेशः, शश्वत् इक। अग्रे कथयति, निपातनात् अव्ययानां भमात्रेटि लोपः इति। इसु सुक्तान्तात् कः इति कादेश्च इति कादेश्च न भवति। नाम निपातनवशात् सूत्रे निपातितः शब्दः कः? शाश्वतिकः इति। तर्हि अत्र मूलशब्दः कः? शश्वद् इति खलु? शाश्वतिकः शश्वद् इति खलु वर्तते। अतः अत्र टी प्रसङ्गः कः इति मया नावगम्यते न वा? व्याख्यात्रा टीलोपप्रसङ्गः, टीलोपः उच्यते खलु। निपातनात् अव्ययानां भमात्रे टीलोपः। भत्वं सम्पन्नम् अस्तु शश्वत्
इति अपि च ठञ् ठकः इकादेशः कृतः तत्र शश्वत् इति तकारान्तः शब्दः खलु पुनः पुनः अथवा सदा इत्यस्मिन् अर्थे तकारान्तः शश्वत् इति शब्दः वर्तते। तर्हि प्रकृते टिलोपः यः उच्यमानः वर्तते व्याख्यात्र यः निपात्यमानः वर्तते निपातनात् अव्ययानां भमात्रे टिलोपः अत्र टिलोपस्य अपेक्षा एव नास्ति भोः इति मम भाति। भवन्तः किं चिन्तयन्ति? यतः शश्वत् इत्यत्र टी भागः कः वर्तते अत् तस्य यदि लोपः कृतः तर्हि किम् अवशिष्टम् शाश्व इति अवशिष्टम् शाश्व अथ तु गतः शाश्व इति अवशिष्टम् तर्हि शाश्विकः इति एव स्यात् परन्तु शाश्विकः इति तु इति प्रयोगस्तु न व्यवहृतः खलु केन सूत्रकारेण अतः ओहो अहमेव भ्रान्तः क्षन्तव्यः अग्रे कथयति किम् भवति कदाचित् भ्रान्तिः भवति निपातनात् अव्ययानां भमात्रे टिलोपः इति तत्र मध्ये योजनीयम् इति इसुसुक्तान्तात् कः इति कादेशश्च न भवति इति नाम इदं द्वयमपि न भवति इति मध्ये इति शब्दपदाभावे पङ्क्तेः अवगमनाय भ्रमः जायमानः वर्तते अतः आहत्य समग्रापि पङ्क्तिः चिन्तनीया अस्माभिः किम् निपातनात् वस्तु अव्ययानां भमात्रे टिलोपः इति कश्चन नियमः अत्र प्राप्नोति। शाश्वत स्थाने इकादेशे अस्ति शाश्वत इक इत्यवस्थायां स टिलोपः प्राप्तः परन्तु टिलोपः प्राप्तः यदि तर्हि रूपसिद्धिः न भविष्यति। एवमेव इसुसुक्तान्तात् कः इत्यनेन सूत्रेण तत्र शाश्वत इति तकारान्तः वर्तते अतः तान्तलक्षणः ककारादेशः कादेशः ठकः स्थाने प्राप्नोति सोऽपि नापेक्षितः यतः ठकः स्थाने काकारादेशः जातः तर्हि प्रयोगः कः भविष्यति शाश्वतकः इति प्रयोगः भविष्यति परन्तु सः प्रयोगः न अपेक्षितः प्रयोगः अपेक्षितः शाश्वतिकः इति अतः सः कादेशः अपि अत्र निपातनवशात् न भवति। निपातनं नाम सूत्रे सूत्रकारेण यथा पठितं तत् तथैव स्वीक्रियते इति समीचीनम्। अतः एषा व्यवस्था एवं रीत्या ज्ञातव्या। स्वाभाविकः इत्यर्थः इत्युच्यते अग्रे नाम स्वाभाविकः शाश्वतिकः नाम स्वाभाविकः अथवा सर्वदा यः तिष्ठति स्वभावे एव यः विरोधः भवति परिवर्तनं न प्राप्नोति इति। अस्तु सूत्रस्य अर्थः दृष्टः येषां प्राणिनां यतः शाश्वतिकः विरोधः भवति तत्प्राणिवाचकानां शब्दानां यतः एकवद्भावः भवति समाहारद्वन्द्वे अपि च समाहारद्वन्द्वः एव अत्र भवति इति सिद्धान्तः इदानीम् इतः परं मया अहं चिन्तयामि पुनः पुनः न वक्तव्यः परन्तु मध्ये मध्ये स्मारयन्तु भविष्यामि यतः सः सिद्धान्तः अवश्यं बुद्धौ दृढतया अस्माभिः स्थापनीयः वर्तते अन्यथा अग्रे सर्वथा सर्वात्मना भ्रमः एव भवतु। उदाहरणं दत्तम् अहिनकुलम् कथं विग्रहः अहयो नकुलाश्च अहयश्च नकुलाश्च इति विग्रहः चकारद्वयं सम्पादनीयम् एतेन अहयो नकुलाश्च इति विग्रहः कृतः खलु तथा न वक्तव्यम् वस्तुतः यतः एकचकारयुक्ते सति तु तर्हि तत्र भिन्ना आपत्तिः भवति समुच्चयप्रसङ्गः जायते द्वन्द्वस्य समुच्चयभेदप्रसङ्गः जायते अस्माभिः पठितं खलु परस्परनिरपेक्षस्य अनेकस्य एकस्मिन् अन्वयः समुच्चयः ईश्वरं गुरुञ्च भजस्व अतः प्रकृतेपि अहीन् नकुलाश्च आनय इति यदि कोऽपि वदति तर्हि तत्र क्लेशः स्यात् समुच्चयार्थः स्यात् समासापत्तिः स्यात् अतः अत्र अयं विग्रहः अहयो नकुलाश्च इति यः विग्रहः उच्यमानः वर्तते ग्रन्थकारेण सः विग्रहः परिष्कर्तव्यः
अहिश्च नकुलश्च इति वा वक्तव्यम्, अहयश्च नकुलाश्च इति वा वक्तव्यम्। एकक्षणं पादटिप्पणीं प्रदाय लिखन् अस्मि। अहयः च नकुलाः च इत्येवमेव तत्र विग्रहः प्रदर्शनीयः। समीचीनम्, अस्तु, भवतु। अलौकिकविग्रहः समासः प्रातिपदिकसंज्ञा सुबुलुक अहि नकुल इति अवशिष्यते। विग्रहादिकं कृत्वा अत्र समाहारत्वात् एकवद्भावः नपुंसकलिङ्गम् एकवचनम् अहिनकुलम् इति उपयुज्यते इति प्रयोगः सिद्ध्यति। अग्रे कथयति अनयोः स्वाभाविकः विरोधः प्रसिद्धः। कयोः? अहेः नकुलस्य च। अहि शब्दः इकारान्तः सर्पवाचकः। तत्र हरिवत् रूपाणि भवन्ति। कथयति अनयोः स्वाभाविकः विरोधः। स्वाभाविकः एव विरोधः, नैसर्गिकः विरोधः अस्ति सः। कुत्रापि कथञ्चिदपि अहिः नकुलं पश्यति अथवा नकुलः अहिं पश्यति चेत् तयोः कलहः निश्चप्रचं भवत्येव। कुतः? विरोधो वर्तते इति कृत्वा अग्रे कथयति विरोधो वैरं न तु सहानवस्थितिः। एवं खलु? सह अनवस्थितिः विरोधः न भवति। अस्माभिः सह कस्यचित् स्थितिः अवस्थितिः नास्ति तर्हि सः विरोधः भवति इति वक्तुं न शक्यते। एवं खलु? मया सह कोऽपि न निवसति अथवा मया सह यस्य अवस्थितिः न वर्तते, यत्र अहम् अस्मि तत्र सः अपि नास्ति इति यदि कथयामः तर्हि सः विरोधः न। तथा चेत् मम माता पिता बान्धवाः यैः सह येषु मम वैरभावः नास्ति तेऽपि मम विरोधिनः स्युः यदि तत्र सहानवस्थितिः विरोधः भवति इति यदि उच्येत। अतः विरोधः नाम वैरम् इत्येव, न तु अस्माभिः सह अनवस्थितिः इति। यदि सहानवस्थितिः विरोधः तर्हि तु कथयति अग्रे कः क्लेशः स्यात् इति चेत् तेन छायातपौ इत्यत्र न भवति। पश्यन्तु, छायातपौ एवं खलु? तत्र छायातपयोः सहानवस्थितिः भवति, मिथः अनवस्थितिः भवति। एवं खलु? तत्र सूर्योदयं यदा प्राप्नोति अहः दिवसः तर्हि आतपः भवति। तत्र आतपः छाया च, अनयोः मध्ये काचित् अनवस्थितिः जायते। खलु? यत्र आतपः भवति तत्र छाया न भवति, यत्र छाया भवति तत्र आतपः न भवति। एषा एव अनवस्थितिः वर्तते न वा? एकस्मिन्नेव समये आतपश्चेत् आतपः एव भवति, छाया चेत् छाया एव भवति। छायया आतपः अपि तिष्ठेत् इति न भवति। नाम अत्रैव अस्मिन्नेव स्थाने छाया अपि अस्ति आतपः अपि अस्ति इति न भवति। अथवा अस्मिन् स्थाने आतपः अपि अस्ति चेत् छायया अपि भाव्यम् इति नास्ति। आम्, मध्ये वृक्षः आगच्छति, भवनम् आगच्छति अथवा आतपस्य अवरोधकः यः कोऽपि आगच्छति ततः छाया उत्पद्यते। अतः एतादृश प्रकृते छायातपयोः विरोधः नास्ति, अनवस्थितिः तु अस्ति, विरोधः नास्ति। खलु? विरोधाभावात् तत्र एकवद्भावः अपि न भवति, अपि तु इतरेतरयोगः एव भवति। छायातपौ इत्येव उच्यते इत्यर्थः। एवं खलु? अग्रे कथयति देवासुराः इत्यत्र नायमेकवद्भावः। कश्चन विचारः उच्यमानः वर्तते। वस्तुतः अयं विचारः मूले नास्ति। कश्चन कथयेत् भोः देवानाम् असुराणां च मिथः विरोधः भवति, अतः तत्रापि एकवद्भावः उच्येत। कथं तर्हि देवासुराः इत्युच्यते? देवासुरम् इत्येव खलु वक्तव्यम्।
एवं किल। तर्हि तत्र उच्यते इत्यत्र एकवद्भावो न भवति। तत्र कारणं प्रतिपाद्यते। कुतः एकवद्भावः न भवति चेत् तद्विरोधस्य कादाचित्कत्वात्। तद्विरोधस्य नाम तयोः विरोधः, तद्विरोधः तस्य, तद्विरोधस्य अथवा तेषां विरोधः, तद्विरोधः तेषां केषां देवासुराणां। तेषां विरोधः सर्वदा न भवति, परन्तु कदाचिदेव भवति। कादाचित् एव तेषां विरोधः। कथं कादाचित्कत्वम् इति अग्रे कथयति। अमृतादिप्रयुक्तः कादाचित्क एव तेषां विरोधः। यदा समुद्रमथनवेलायाम् अमृतं निर्गतं, पुराणप्रसङ्गानुसारं समुद्रात् यदा अमृतं निर्गतं तत्समये तु तेषां विरोधः। एवं किल। कुतः मया अमृतं पातव्यम्, अस्माभिः अमृतं पातव्यम्, अस्माभिः अमृतं पातव्यम् इति कृत्वा। परन्तु अग्रे कथयति अमृतमथनादिकाले तेषां विरोधः भावात्। अमृतमथनादिकाले तु तेषां विरोधः नासीदेव। अतः एव ते मिलित्वा परस्परं मिथः साहाय्यं कृत्वा सुमेरुपर्वतं मध्ये संस्थाप्य ततः समुद्रमन्थनम् अकार्षुः। अतः अभिप्रायः एषः, नाम येषां विरोधः शाश्वतिकः नास्ति, सर्वदा न तिष्ठति, कादाचित्क एव अस्ति। अयमेकवद्भावस्तु तत्रैव यत्र विरोधः शाश्वतिकत्वं भजते इति, यथा अहिनकुलम् इति। एवं किल। एतावान् विचारः अत्र कृतः। एकम् उदाहरणं प्रदत्तम् अहिनकुलम्। इदानीम् अग्रे कश्चन विचारः अत्र उच्यमानः वर्तते। अग्रे उदाहरणमपि उपस्थापयिष्यते। अपि च तत्र आगम्यमाना काचित् समस्या अपि चर्चयिष्यते। तदर्थं ननु इत्यतः आरम्भं करोति। किं कथयति पश्यन्तु। व्याख्यातारं पश्यन्तु। ननु विभाषा वृक्ष मृग तृणधान्य व्यंजन पशु शकुन्यश्व वडव पूर्वापराधरोत्तराणाम्। अचिरेण एव अस्माभिः सूत्रद्वयं पठित्वा इदं सूत्रं पठिष्यते। किञ्चित् पुस्तके एव यदि भवन्तः किञ्चित् अग्रे पश्यन्ति यदि, तर्हि तत्र इदं सूत्रं विद्यमानं वर्तते। तर्हि कथयति ननु विभाषा वृक्ष मृग इति सूत्रे पशुशकुनि द्वन्द्वयोः एकवद्भाव विकल्पः वक्ष्यते। खलु वृक्ष मृगादिषु मध्ये पश्यन्तु, तत्र अवधानेन पश्यन्तु, तत्सूत्रं पश्यन्तु, तत्र दृष्टिः भवतु। अन्यथा तस्य सूत्रस्य अवगमनं विना अथवा तस्य सूत्रस्य सामान्य परिचयं विना अत्र यः विचारः प्रचलन् अस्ति तस्य विचारस्य स्पष्टता न स्यात्। किं कथयति तत्र पश्यन्तु। वृक्षमृगतृणधान्य व्यञ्जन पशुशकुनि, पशुशब्दः शकुनि शब्दः अपि पठितः वर्तते। अतः कथयति अत्र किम् इति सूत्रे पशुशकुनि द्वन्द्वयोः, नाम तस्मिन् तत्सूत्रपठनवेलायां पशुवाचकानां शब्दानां शकुनि नाम पक्षी, पक्षिवाचकानां च शब्दानां द्वन्द्वे समाहारद्वन्द्वे एकवद्भावः वक्ष्यते, अग्रे वक्ष्यते। समीचीनम्। तस्य तावत्, तस्य नाम वृक्षमृगतृणधान्य इत्यस्य तावत् गोमहिषं गोमहिषाः, पशुवाचकानाम् अत्र विकल्पेन अस्ति समाहारः। एकत्र समाहारः, अपरत्र एकवद्भावेन समाहारः, अपरत्र इतरेतरयोगद्वन्द्वः। तस्य तावत् गोमहिषं गोमहिषाः इति तु पशुवाचकानां समाहारः। पक्षिवाचिकानाम् अग्रे उच्यते हंसचक्रवाकं हंसचक्रवाकाः। अत्र पक्षीणां विकल्पेन समाहारः, यत्र समाहारः तत्र हंसचक्रवाकं, यत्र इतरेतरयोगः तत्र हंसचक्रवाकाः। इत्यत्र अवकाशः कस्य विभाषा वृक्षं मृगतृणधान्य इत्यस्य, एतेषु प्रयोगेषु अवकाशः वर्तते, तस्य तत्र विनियोगः भवति। अग्रे कथयति एतावन्तं विषयं बुद्धौ स्थापयन्तु।
येषाञ्चेति नाम यत् सूत्रम् अस्माभिः अधुना पठ्यमानं वर्तते। येषाञ्च विरोधः शाश्वतिकः इत्यस्य नाम इति सूत्रस्य अहिनकुलम् इत्यत्रावकाशः। अहिनकुलम् इत्यत्र अस्य अवकाशः वर्तते। अस्माभिः अधुनैव अहिनकुलम् इति उदाहरणं पठितम्। एवं तर्हि पुनः अयं विषयः अवधानेन अवधारणीयः। गोमहिषं गोमहिषाः इत्यादि पशुवाचकशब्देषु विकल्पेन एकवद्भावार्थं विभाषा वृक्षमृगतृणधान्य इत्यस्य सूत्रस्य सावकाशत्वं वर्तते। अपि च हंसचक्रवाकः इति शकुनिवाचकेषु अपि तस्य सावकाशत्वं वर्तते। एवं अहिनकुलम् इत्यादिषु अस्य नाम येषाञ्च विरोधः शाश्वतिकः इत्यस्य सूत्रस्य अवकाशः वर्तते। एवं खलु। परन्तु गोमहिषं गोमहिषाः इति येषाञ्च विरोधः शाश्वतिकः इति न प्राप्नोति, नाम नित्यतया न कर्तुं शक्नोति। गोमहिषयोः विरोधः स्यान्नाम तथापि तत्र नित्यप्राप्तौ एव सः विकल्पः आरभ्यते। गोमहिषं गोमहिषाः इत्यादौ येषाञ्च विरोधः शाश्वतिकः इति न प्रवर्तते। कुतः? अन्यथा नित्यता स्यात्। एवमेव अहिनकुलम् इत्यत्र विभाषा वृक्ष मृगतृणधान्य इति न प्रवर्तते। कुतः? यत् क्षुद्रजन्तवः तत्र न पठिताः। कुत्र? विभाषा वृक्ष मृगतृणधान्य इत्यत्र पठिताश्चेदपि अहिनकुलाः तत्र नान्तर्भवन्ति। अतः एषु प्रयोगेषु अनयोः द्वयोः अपि सावकाशत्वं वर्तते। तर्हि द्वयोः अपि सूत्रयोः कृते पर्याप्तः अवसरः अस्ति भिन्न भिन्न उदाहरणस्थले प्राप्त्यर्थं। परन्तु अग्रे कथयति गोव्याघ्रं काकोलूकम् इत्यादौ तदुभयं प्रसक्तम्। गोव्याघ्रं पश्यन्तु, गौः एकः पशुः, व्याघ्रः इत्यपि कश्चन पशुः। काकोलूकम् इत्यत्र पश्यन्तु, काकः कश्चन पक्षी नाम कश्चन शकुनिः, उलूकः अपि कश्चन शकुनिः अर्थात् पक्षिः। अतः एतत् प्रयोगद्वये सूत्रद्वयमपि प्रवर्तते। कथं? विभाषा वृक्षमृगतृणधान्य इत्यत्र पशुशब्दोऽपि पठितः, शकुनीशब्दोऽपि पठितः। येषाञ्च विरोधः शाश्वतिकः इत्यत्र इति कथमत्र प्रवर्तते? यतः प्रकृते येषाञ्च विरोधः नाम प्रकृते ये पठिताः सन्ति गोव्याघ्रादयः काकोलुकादयश्च तेषु च अपि परस्परं शाश्वतिकः विरोधः भवति। क्षुद्रजन्तवः अत्र न सम्बध्यते। येषाञ्च विरोधः, मया मध्ये क्षुद्रजन्तवः इति उक्तं खलु, तन्न सम्बध्यते। येषाञ्च विरोधः शाश्वतिकः विभाषा वृक्षमृग इत्यादि सूत्रयोः अयं विचारः प्रवर्तमानः वर्तते। एवं खलु। तर्हि एतदुदाहरणद्वयं तादृशं वर्तते। गोव्याघ्रम् अपि च काकोलूकम् इत्यत्र सूत्रद्वयस्यापि प्रवृत्तिः अस्ति। यतः गवां व्याघ्राणाञ्च मिथः सर्वदा विरोधः भवति। एवमेव काकानाम् उलूकानाञ्च मिथः सर्वदा विरोधः भवति इति कृत्वा येषाञ्च विरोधः शाश्वतिकः इत्यनेन नित्यतया प्रकृते एकवद्भावस्य प्राप्तिः जायमाना वर्तते। एवमेव विभाषा वृक्षमृग इत्यत्र पशु शब्दः पठितः, अतः गो शब्दः पशुवाचकः, व्याघ्रशब्दो पशुवाचकः वर्तते, अतः विकल्पेन एकवद्भावः प्राप्तः तेन। शकुनि शब्दः अपि पठितः इति कृत्वा काकशब्दः शकुनिवाचकः, उलूकशब्दः अपि शकुनिवाचकः अर्थात् पक्षिवाचकः इति कृत्वा तत्रापि विकल्पेन एकवद्भावः तेन प्राप्यमाणः वर्तते। इति अस्याम् अवस्थायां किं कुर्मः इति चेत् एतादृशी अवस्था यदा प्राप्यते तदा अस्माभिः एकः नियमः पठितः वर्तते। किम्? विप्रतिषेधे परं कार्यम्। येषाञ्च विरोधः शाश्वतिकानाम् इति सूत्र, येषाञ्च विरोधः शाश्वतिकः इत्यत्र इति सूत्रं भवति नवमं सूत्रं चतुर्थे पादे। विभाषा वृक्षमृगतृणधान्य इत्यादि सूत्रं भवति द्वादशं सूत्रं।
तर्हि उभयोः मध्ये परशास्त्रं किम् इत्येतत् वृक्षं विभाषा वृक्षमृगतृणधान्य इत्यादि शास्त्रं परशास्त्रं परत्वं भजते। परत्वं तच्छास्त्रस्य वर्तते इति कृत्वा तस्य अत्र प्राप्तिः जायमाना वर्तते। क्व गोव्याघ्रं काकोलूकम् इति। परन्तु गोव्याघ्राः अथवा गोव्याघ्रौ एवमेव काकोलूकाः अथवा काकोलूकौ इति प्रयोगः इतरेतरयोगद्वन्द्वे नापेक्षितः, अनिष्टः प्रयोगः। नाम विकल्पेन अत्र एकवद्भावः नापेक्षितः। अर्थात् विभाषा वृक्षमृगतृणधान्य इति सूत्रस्य परतः विद्यमानस्य अपि प्रकृते प्रवृत्तिः न भवति। नाम विप्रतिषेधे परं कार्यमत्र न भवति, अथवा पूर्वपरनित्यान्तरङ्गापवादानाम् उत्तरोत्तरवलीयम् इति कार्यमत्र न भवति। पूर्वापेक्षया परत्वस्य अत्र बलीयस्त्वं न भवति। तदेव कथयति अग्रे व्याख्याता, तत्र परत्वाद् वक्ष्यमाण विभाषा प्राप्नोति इत्याशङ्क्याः। नाम वक्ष्यमाण विभाषा का विभाषा वृक्ष मृगतृणधान्य इत्यादि सूत्रमेव वक्ष्यमाण विभाषा वर्तते। सा विभाषा अत्र प्राप्नोति इत्याशङ्क्याः। नाम इति शङ्कां मनसि कृत्य कथयति। किं कथयति? मूले द्रष्टव्यं गोव्याघ्रमिति चकारेणेति। नाम गोव्याघ्रं काकोलूकं मूले पश्यन्तु। इत्यादौ परत्वात् विभाषा वृक्षमृगतृणधान्य इति प्राप्तं चकारेण बाध्यते इत्यर्थः। चकारः क्व? येषाञ्च विरोधः शाश्वतिकः इति कथयति अग्रे। येषाञ्चेति चकारेण इत्यर्थः। एतच्च भाष्ये स्पष्टं, भाष्ये एवम् उक्तम् अस्ति। अतः न विभाषा परत्वात् विभाषा प्राप्तौ सत्यां चकारेण तत्र पुनः विधानेन, पुनः एकवद् विधानेन नित्यतया एकवद् भावः एव भवति इति चकारपाठस्य फलं वर्तते। क्व? येषाञ्च विरोधः शाश्वतिकः। अयं सिद्धान्तः भाष्ये उक्तः वर्तते। तद् भाष्ये यथा उक्तं वर्तते अस्माभिः तद्वत् एव तद् अङ्गीकार्यम्। भाष्ये च कां युक्तिं पुरस्कृत्य चकारग्रहणसामर्थ्येन तत्र येषाञ्च विरोधः शाश्वतिकः इत्यस्य एव प्रवृत्ति गोव्याघ्रं काकोलूकम् इत्यत्र तदर्थं तु भाष्यं सकृत् उद्घाट्य अस्माभिः अवलोक्यते चेत् तत्र अवगमनं सुतरां भवति। एवं किल? इति एतावान् विषयः एतस्मिन् सूत्रे भवति। तत्र इतः परं वयम् अग्रिमं सूत्रं पठिष्यामः। अग्रिमं सूत्रं शूद्राणाम् अनिर्वसितानाम् इति वर्तते। तत्र एतादृशानि नाम येषाञ्च विरोधः शाश्वतिकः इत्यस्य अन्यानि उदाहरणानि अपि अस्माभिः चिन्तयितुं शक्यन्ते। अग्रिमं सूत्रं पश्चात् पठामः। अन्यानि उदाहरणानि आदौ चिन्तयामः। यथा वृत्तिकारेण उदाहरणं दत्तं। किं? मार्जारमूषकम् इति। मार्जारस्य मूषकस्य च सर्वदा विरोधः भवति, जगत् प्रसिद्धः। अतः तत्रापि येषाञ्च विरोधः शाश्वतिकः इत्यनेन एकवद्भावः वक्तव्यः। समीचीनम्। मार्जारमूषकादीनाञ्च वृक्षमृगतृणधान्य इत्यादिषु अन्तर्भावः नास्ति, अतः तदुदाहरणं प्रकृते सम्भवति। सद्यः इदानीं यथा सद्यः अस्माकं तत्र प्रतिवेशिदेशः वर्तते पाकिस्तानं भारतञ्च, तर्हि तत्र सद्यः वर्तमानविरोधः वर्तते। तर्हि किं तत्र अस्माभिः एकवद्भावः कर्तुं शक्यते? भारत पाकिस्तानम् इति वक्तुं शक्यते इत्येतत् न। कुतः न? यतः सः विरोधः शाश्वतिकः न। अधुना उत्पन्नः अस्ति सः विरोधः, सः भिन्नः विषयः।
केभ्यश्चित् दशकेभ्यः पूर्वं सः विरोधः उत्पन्नः। ततः पूर्वं तु तत्र भारतमेव आसीत्। तत्रत्याः जनाः, अस्माकम् आचार्यः पाणिनिः तत्रैव पठितवान्। सर्वत्र वैदिकी संस्कृतिः आसीत्। मानवस्य दुष्टबुद्धिः कारणात् अग्रे विरोधः उत्पन्नः। वस्तुतः शाश्वतिकः विरोधः तत्र नास्ति। अतः प्रकृतसूत्रेण एकवद्भावाय शाश्वतिकविरोधः क्व अस्ति इति अस्माभिः द्रष्टव्यम्। भवतु इति एतावान् विषयः अस्माभिः अद्य पठितः। श्वः शूद्राणाम् अनिर्वसितानाम् इति सूत्रमादाय अग्रे पठिष्यामः। सद्यः अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।